रुचिरा तृतीयो भागः अष्टम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः षष्ठः पाठः गृहं शून्यं सुतां विना। यह पाठ कन्याओं की हत्या पर रोक और उनकी शिक्षा सुनिश्चित करने की प्रेरणा हेतु निर्मित है। समाज में लड़के और लड़कियों के बीच भेदभाव की भावना आज भी समाज में यत्र तत्र देखी जाती है, जिसे दूर किए जाने की आवश्यकता है। संवादात्मक शैली में इस बात को सरल संस्कृत में प्रस्तुत किया गया है। शालिनी ग्रीष्मावकाशे पितृगृहम् आगच्छति, सर्वे प्रसन्न मनसा तस्याः स्वागतं कुर्वन्ति, परं तस्याः भ्रातृजाया उदासीना इव दृश्यते। शालिनी भ्रातृजाये चिंतिता इव प्रतीयसे, सर्वं कुशलं खलु। माला आम शालिनी कुशलिनी अहम्, तदर्थं किं आनयानि, शीतल पेयम् चायम् वा। शालिनी अधुना तो किमपि न वांछामि, रात्रौ सर्वैः सह भोजनमेव करिष्यामि। भोजनकालेपि मालायाः मनोदशा स्वस्था न प्रतीयते स्म, परं सा मुखेन किमपि नोक्तवती। राकेशः भगिनी शालिनी दृष्ट्या त्वं समागता, अद्य मम कार्यालये एका महत्वपूर्णा गोष्ठी सहसैव निश्चिता, अद्यैव मालायाः चिकित्सिकया सह मेलनस्य समयः निर्धारितः, त्वं मालया सह चिकित्सिकां प्रति गच्छ, तस्याः परामर्शानुसारं यद्विधेयं तत् सम्पादय। शालिनी किमभवत्, भ्रातृजायाः स्वास्थ्यं समीचीनं नास्ति, अहं तु ह्यः प्रभृति पश्यामि, सा स्वस्था न प्रतिभाति इति प्रतीयते स्म। राकेशः चिन्तायाः विषयः नास्ति, त्वं मालया सह गच्छ, मार्गे सा सर्वं ज्ञापयिष्यति। माला शालिनी च चिकित्सकां प्रति गच्छन्त्यौ वार्ता कृतः। शालिनी किमभवत् भ्रातृजाये, का समस्या अस्ति? माला शालिनी अहं मासत्रयस्य गर्भं स्वकुक्षौ धारयामि, तव भ्रातुः आग्रहः अस्ति यत् अहं लिङ्गपरीक्षणं कारयेयं, कुक्षौ कन्या अस्ति चेत् गर्भं पातयेयम्। अहम् अतीव उद्विग्ना अस्मि, परं तव भ्राता वार्तामेव न शृणोति। शालिनी भ्राता एवं चिन्तयितुमपि तं प्रभवति, शिशुः कन्या अस्ति चेत् वधारः, जघन्यं कृत्यमिदं, त्वं विरोधं न कृतवती, सः तव शरीरे स्थितस्य शिशोः वधार्थं चिन्तयति, त्वं तूष्णीं तिष्ठसि। अधुनैव गृहं चल, नास्ति आवश्यकता लिङ्गपरीक्षणस्य। भ्राता यदा गृहम् आगमिष्यति अहं वार्तां करिष्ये। संध्याकाले भ्राता आगच्छति, हस्तपादादिकं प्रक्षाल्य वस्त्राणि च परिवर्त्य पूजागृहं गत्वा दीपं प्रज्वालयति, भवानी स्तुतिं चापि करोति। तदनन्तरं चायपानार्थं सर्वेपि एकत्रिताः। राकेशः माले तं चिकित्सिकां प्रति गतवती आसीः, किम् अकथयत् सा? माला मौनमेवाश्रयति, तदेव क्रीडन्ती त्रिवर्षीया पुत्री अंबिका पितुः क्रोडे उपविशति, तस्मात् चाकलेहं च याचते।
राकेशः अम्बिकां लालयति चाकलेहं प्रदाय तां क्रोडात् अवतारयति। पुनः मालां प्रति प्रश्नवाचिकां दृष्टिं क्षिपति। शालिनी एतत् सर्वं दृष्ट्वा उत्तरं ददाति। शालिनी: भ्रातः, त्वं किं ज्ञातुमिच्छसि? तस्याः कुक्षी पुत्रः अस्ति पुत्री वा? किमर्थम्? षण्मासानन्तरं सर्वं स्पष्टं भविष्यति। समयात् पूर्वं किमर्थम् अयम् आयासः? राकेशः: भगिनी, त्वं तु जानासि एव अस्माकं गृहे अम्बिका पुत्ररूपेण अस्त्येव। अधुना एकस्य पुत्रस्य आवश्यकता अस्ति। तर्हि? शालिनी: तर्हि कुक्षिपुत्री अस्ति चेत् हन्तव्या? तीव्रस्वरेण: हत्यायाः पापं कर्तुं प्रवृत्तोऽसि त्वम्? राकेशः: न, हत्या तु न। शालिनी: तर्हि किमस्ति निर्घृणं कृत्यमिदम्? सर्वथा विस्मृतवान् अस्माकं जनकः कदापि पुत्री पुत्रयोः विभेदं न कृतवान्। सः सर्वदैव मनुस्मृतेः पङ्क्तिमिमाम् उद्धरति स्म: आत्मा वै जायते पुत्रः पुत्रेण दुहिता समा। त्वमपि सायं प्रातः देवी स्तुतिं करोषि? किमर्थं सृष्टेः उत्पादिन्याः शक्त्याः तिरस्कारं करोषि? तव मनसि यति कुत्सिता वृत्तिः आगता। इदं चिन्तयित्वैव अहं कुण्ठिता अस्मि। तव शिक्षा वृथा। राकेशः: भगिनी, विरम विरम, अहं स्वापराधं स्वीकरोमि, लज्जितश्चास्मि। अद्य प्रभृति कदापि गर्हितमिदं कार्यं स्वप्नेऽपि न चिन्तयिष्यामि। यथैव अम्बिका मम हृदयस्य सम्पूर्णस्नेहस्य अधिकारिणी अस्ति, तथैव आगन्ता शिशुः अपि स्नेहाधिकारी भविष्यति, पुत्रः भवतु पुत्री वा। अहं स्वगर्हितचिन्तनं प्रति पश्चात्तापमग्नः अस्मि। अहं कथं विस्मृतवान्? यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः, यत्रैताः न पूज्यन्ते सर्वास्तत्राफलाः क्रियाः। अथवा चतुर्दशगुणा मातेति। त्वया सन्मार्गः प्रदर्शितः भगिनी, कनिष्ठापि त्वं मम गुरुरसि। शालिनी: अलं पश्चात्तापेन तव मनसः अन्धकारः अपगतः, प्रसन्नतायाः विषयोऽयं। भ्रातृजाये आगच्छ, सर्वां चिन्तां त्यज। आगन्तुः शिशोः स्वागताय च सन्नद्धा भव। भ्रातः, त्वमपि प्रतिज्ञां कुरु, कन्यायाः रक्षणे तस्याः पाठने दत्तचित्तः स्थास्यसि। पुत्रीं रक्ष, पुत्रीं पाठय इति सर्वकारस्य घोषणेयं तदैव सार्थिका भविष्यति, यदा वयं सर्वे मिलित्वा चिन्तनमिदं यथार्थरूपं करिष्यामः। या गार्गी सुतचिन्तने नृपनये पाञ्चालिका विक्रमे, लक्ष्मीः शत्रुविदारणे गगनं विज्ञानाङ्गणे कल्पना, इन्द्रोद्योगपथे चले खेलजगति, ख्याताभितः साइना सेयं स्त्री सकलाशु दिक्षु सबला, सर्वैः सदोत्साह्यताम्। या गार्गी श्रुतचिन्तने नृपनये पाञ्चालिका विक्रमे, लक्ष्मीः शत्रुविदारणे गगनं विज्ञानाङ्गणे कल्पना, इन्द्रोद्योगपथे चखिल जगति, ख्याताभितः साइना
सेयम् स्त्री सकलाशु दिक्षु सबला सर्वै सदोत्साह्यताम्। शब्दार्थ भ्रातृजाया भाभी, वांछामि चाहता हूँ, सह साथ, दिष्टया भाग्य से, ह्यः कल, सार्धम साथ, उभे दोनों, कुक्षौ कोख में, उद्विग्न चिंतित, वधारहा वध के योग्य, क्रोड़े गोदी में, आयासह प्रयास, निर्घृणम घृणा योग्य, दुहिता पुत्री, निधाय रखकर, गर्हितम निंदित, कनिष्ठा छोटी, अपगतः दूर हो गया, सन्नद्धः तैयार, श्रुतचिंतने तत्वों के चिंतन मनन में, शत्रु विदारणे शत्रुओं को पराजित करने में, सकलासु सभी, दिक्षु दिशाओं में, सबला बल से युक्त, उत्साहियताम प्रोत्साहित करें।